सर्वेभ्यः साहित्यानुरागिभ्यो नमो नमः। संस्कृतभाषोपनिबद्धं सद्यः प्रकाशितं पुस्तकचतुष्टयं मत्पुरतो वर्तते। प्रथमं पुस्तकं तावत् वर्तते रात्रिर्गमिष्यति इति शीर्षकान्वितम्। एतत् पुस्तकं व्यङ्ग्यकाव्यसङ्ग्रहः खलु वर्तते। प्रणेता चास्य कवितासङ्ग्रहस्य वर्तते। सुप्रसिद्धो गद्यकारः व्यङ्ग्यकारः कविश्च संस्कृतभाषायाः संस्कृते समकालिक बोधसमन्वितं साहित्यं बहुलं विरचयन् वर्तते। अयं रचनाकारः प्रमोदकुमार नायक इति नामधेयः। प्रमोदकुमारनायकस्य विपुलं साहित्यम् एतावता प्रकाशितम्। उवाच कण्डूकल्याणः इति व्यङ्ग्यकथासङ्ग्रहः, गर्तः कथासप्ततिः, शबरी, स्वर्गादपि गरीयसी इति पुनः व्यङ्ग्यकथासङ्ग्रहचतुष्टयं वर्तते। स्वर्गपुरे इति व्यङ्ग्योपन्यासः अस्य वर्तते। अधरं मधुरम् इति परस्तात् प्रकाशितं व्यङ्ग्यकथासङ्ग्रहः, पुनः दारिद्र्यशतकम् इति शतककाव्यम् एतस्य वर्तते। मुक्तछन्दसा विरचितं, दारिद्र्यवर्णनान्वितं वर्तते, वेदनासमन्वितं वर्तते। तत्र व्यङ्ग्यच्छटा राराजते। ये शोषकाः जनाः सन्ति, ये सामान्यान् जनान् पीडयन्ति, सन्त्रासयन्ति, तान् प्रति व्यङ्ग्यबाणप्रहाराः अनेन गद्यकारेण विहिताः। हास्यव्यङ्ग्यकथाक्षेत्रे अयं नायकायते। नवीनाः प्रयोगाः अनेन स्वकथासु कवितासु च विहिताः। नवीनाः उद्भावनाः अपि कृताः, यथा स्वर्गपुरे इति उपन्यासः स्वर्गभूमौ वस्तुतः भ्रमयति पाठकान्, किन्तु स्वर्गभूमौ धरित्र्याः इदानीन्तनी कीदृशी दशा इति सा आरोपिता वर्तते। राजनीतिकं परिदृश्यं समकालिकभारतस्य बहुधा विन्यस्तं वर्तते प्रमोदकुमारनायकस्य रचनासु। अधिकं नोक्त्वा एतत् नवीनं यत् पुस्तकं वर्तते, एतस्य रात्रिर्गमिष्यति इति शीर्षकान्वितं व्यङ्ग्यकथासङ्कलनं, व्यङ्ग्यकाव्यसङ्कलनं वर्तते, न कथासङ्कलनम्। एतत् पुस्तकं 24-द्विसहस्रतमे अब्दे प्रकाशितं, 2024 प्रकाशितम् इत्यपि वक्तुं शक्यते। बनारस मार्केण्टाइल् कोम्पनी कोलकाता इति प्रकाशकः वर्तते। महता अध्यवसायेन पुस्तकमिदं प्रकाशितं वर्तते। षष्टि काव्यानि संस्कृत भाषोपनिबद्धानि मुक्तछन्दसा निबद्धानि अत्र वर्तन्ते। पुस्तकस्यास्य मूल्यं 500 रूप्यकाणि वर्तते। स्वमात्रे अन्नपूर्णादेव्यै, पित्रे श्री रघुनाथनायकाय च इति पितृभ्यां पुस्तकमिदं समर्पयति ग्रन्थकारः, व्यङ्ग्यकथाकारः, रातिर्गमिष्यति इति पुस्तकस्य लेखको वा। एतस्मिन् पुस्तके प्रास्ताविकं मम वर्तते। साग्रहं प्रास्ताविकं मया लेखापितं। तदेव प्रास्ताविकं पठित्वा एतस्य पुस्तकस्य परिचयं दातुमीहे। एतेन दिङ्मात्रदर्शनं स्थालीबुलाकन्यायेन पुस्तकस्यास्य वस्तुनः स्यादिति मन्ये। प्रास्ताविके मया लिखितं, कविता कालप्रवाहं विषयीकुरुते, निरूपयति वा। स च कालप्रवाहोऽपि द्विविधः, अखण्डश्च सखण्डश्च। अखण्डस्तु कालः सर्वस्माद् वस्तु जातादनवच्छिन्नो, ब्रह्माण्डं च सखण्डं कालं च अवच्छिनोति। दिगप्यनेन अवच्छिन्ना
सखण्डः कालः पुनः दिग्वच्छिन्नतां गतः। कभी उभौ अपि कालौ काव्य निरूपयति इति स कालप्रवाहम् अधितिष्ठति। स च अतीतं वर्तमानं च तथा भविष्यमेव चेति त्रिविधमपि कालं प्रातिभेन चक्षुषा उन्मीलयति। त एते त्रिविधाः कालाः यस्मिन्नखण्डे काले अनाथचक्रन्यायेन पिनद्दास्तमप्यसौ तेनैव चक्षुषा प्रातिभेन पश्यति। अतएव कालस्य महातेजाः अश्वः भुवनानि आरुह्य समस्तं ब्रह्माण्डमौ रत्नं धावन्नास्ते निखिलानि ब्रह्माण्डानि तस्मिन् विश्राम्यन्ति किन्तु कवयो विपश्चितस्तमप्यारोहन्तीति अथर्ववेदीयम् इति अथर्ववेदीये कालसूक्ते ऋषिराह। कालो अश्वो वहति सप्तरश्मि सहस्राक्षो यजिरो भूरिरेताः तमारोहन्ति कवयो विपश्चितस्तस्य चक्राभूनानि विश्वा। खण्डकालमखण्डं च कालं परामृशन् अयं कविः वर्तमानस्य विसङ्गतिं दलितजनानां दीनतां तेषां जीवनस्य विडम्बनां सत्तामदलोलुपैः प्रवर्तितं दुरन्तं शोषणचक्रमपि भूतार्थोन्मीलनपरया दृशा शब्दयति। तस्य च वर्तमानस्य भाविनीं परिणतिं दुरन्तस्यापि कालस्य अतिक्रमणसामर्थ्यमप्यसौ मानवगतं वर्णयति। प्रमोदनायकस्य काव्यं रसिकान् कामं उन्दिलान् न कुर्यात्। यतो हि अयं न निरूपयति नायिकानां बिम्बोकं मोट्टायितं कुट्टमितं न वा प्रस्तौति शोभां विलासं विच्छित्तिं रसराज शृङ्गारपरके लोलुठ्यमानानां कामिनां धीरललितानां वा लीलायितम्। अयमभिधायाः कविर्वर्तते। विधामूलकः अलङ्कारः अस्य काव्ये अहमहमिकया परा पतन्ति। रुद्रटेन त्रयोविंशतिः अलङ्काराः वास्तवमूलकाः अलङ्काराः इति परिभाषिताः। ते सन्ति सहोक्तिः समुच्चयः जातिः यथासङ्ख्यं भावः पर्यायः विषमः अनुमानं दीपकः परिकरः परिवृत्तिः परिसंख्या हेतुः कारणमाला व्यतिरेकः अन्योन्यम् उत्तरं सारः सूक्ष्मः लेशः अवसरः मिलितः एकावली च। एते अलङ्काराः प्रायः प्रमोदनायकस्य कवितायां स्वतो अवतरन्ति। मया तु आभ्यन्तरबाह्येति भेदेन दैविध्यम् अलङ्कारतत्त्वस्य परिकल्प्य बाह्याः अलङ्काराः पञ्चधा विभाजिताः वृत्तिमूलक रीतिमूलक विरोधमूलकोपम्यमूलक सङ्घटनामूलकेति भेदेन। एतेषु भेदेषु प्रमोदनायको न वृत्तिमूलकान् रीतिमूलकान् वा अलङ्कारान् प्रयुनक्ति किन्तु विरोधमूलकान् अलङ्कारान् सविशेषमापादयति स्वकविताविश्वे। अयं वास्तवमूलकेषु अलङ्कारेषु वैषम्यं विरोधालङ्कारसम्मूर्छितं विनिवेशयति। आचार्यैः विडम्बना व्यत्यासः तिरस्कारश्चेति विशिष्टाः अलङ्काराः प्रतिपादिताः विस्तरस्तस्मद्ग्रन्थेषु द्रष्टव्यः। विडम्बना व्यत्यासः तिरस्कारश्च विषमं च विपर्यासो विषादश्चापि इति एते अलङ्काराः अपि अलङ्कुर्वन्ति प्रमोदनायककविता संसारम्। संस्कृतकवितायाः अयं कालः प्रश्नोत्थापनकालो वर्तते। कविता प्रश्नान् उत्थापयति। प्रश्नैः समाजगतं वैषम्यं विसङ्गतिं विडम्बनां च अनुभावयति। प्रमोदनायकस्य काव्यं रसरञ्जनायै मनोविनोदाय च नास्ति। अयं तीक्ष्णैः प्रश्नैः सचेतसां चेतांसि उट्टङ्कयति। अस्य काव्यस्य विभीषिकायाः बीभत्सस्य अनुभवः विशेषायते। एतेन बीभत्समानः पाठकः समाधानं स्वयं गवेषन्ताम्। तिङ्मात्रम् उदाह्रियते। सर्वे भद्राणि पश्यन्तु। ऋषिकण्ठविनिसृतो महामन्त्रः। सर्वं किमपि स्वर्गीयम् अमृतविधौतम् अथ च विना कारणेन केनापि अस्तङ्गतः दिनकरः कृतायामपि आकुलप्रार्थनायां नायं पुनरायाति सप्ताश्ववाहनः चतुर्दिक्षु अन्धकारः घनः अन्धकारः त्रियामायाः मध्यमप्रहरः हिंसादेशपरश्रीकाररतानां बीभत्सश्चीत्कारः। प्रमोदनायको निर्भीकः कविः। परंपरा स्वार्थलोलुपैः निर्गणैः दुरुपयोजिता। ऋषीणां वचनानि दुर्विनियोजितानि।
एतेन तेषां स्वार्थान्धानां दुरुद्यमेन कीदृशी विसङ्गतिर्जातेति स निदर्शयति। पुनः उदाहरणं वर्तते। कथमाचरणत्रुटिवशात् शापग्रस्ताः देवाः यक्षाः किन्नराः गन्धर्वाः प्रजायन्ते दलितरूपेण यापयितुं शापकालं शबरीशम्बूककैवर्तनामभिः पुनः प्रत्यावर्तन्ते दिव्यशरीरेण। अथ च तस्य मुक्तिर्नास्ति, नास्ति पुनः वैकुण्ठे प्रवेशः, नासौ शापग्रस्तः, नापि तस्योद्धारणाय अवतरति भगवान् प्रणतार्तिहारी। समाज दृष्टिः सामाजिकन्यायस्य कृते सङ्घर्षभावना परिव्याप्नोति नायकस्य काव्यं, किन्तु दीनानां हीनानां कृते कारुण्यतरङ्गिणी तत्रान्तर्वहति। अन्ततोऽस्य कवेः करुणा महाकरुणायां विश्राम्यति। पारदर्शनोऽस्य चैतन्यं सीमितस्य कालस्य बन्धनानि त्रोटयित्वा अखण्डकालसत्तायां विश्राम्यति। पूर्वाकाशस्य इदम् उदाहरणं वर्तते। पूर्वाकाशस्य कोमलाः किरणाः भासयन्ति सुदक्षाः ऐन्द्रजालिका इव धरित्रीं सुन्दरीं कालकलनिनादिनीं हसन्ती कालकलनिनादिनी हसन्ती तटिनी अन्तःपुरवासिनां मत्स्यादीनां हास्येन यथा अधिकं शोभते तत्र वृक्षराजिः पक्षिणां दिव्यकूजनेन मलयपवनवशेन प्रवहति त्यागस्य सत्यस्य विवेकस्य गिरिराजः हिमालयः लतिकासु पुष्परूपेण। अतीतस्य समकालिकीं व्याख्यामयं कविः करोति। यक्षः स्याद्वा शम्भूको वा स्यात् कविना एतेषां पात्राणां समकालिकी व्याख्या विहिता। अतीतं च वर्तमानं च क्रोडीकरोति अतीतेन वर्तमानं वर्तमानेन च अतीतमयं व्याख्याति। महान्ति आख्यानानि अस्मिन्नस्माकं काले विध्वंसं प्राप्तानि। ऋषे दीर्घतमसः अस्य वामीये सूक्ते निरूपितौ पक्षिणौ जीवात्मानौ प्रतीकभूतौ तौ प्रतीकौ तौ प्रतीकभूतौ सम्प्रति विपर्यासं यातौ। तयोरेकः भोक्ता सर्वग्राही दरिद्राणां सर्वस्वं चूषयन्नास्ते अपरश्च अपरत सर्वस्वस्तं पश्यति। एवमेव महाभारतीयस्य प्रभासतीर्थस्यापि महिमा अस्तङ्गतः यादवानां पारस्परिककलहाडम्बरेण। प्रभा पुनः उदाहरणं दीयते। प्रभासो हि तीर्थचय नाम पापक्षालनाय ये वा तत्र गताः स्वजनैः बन्धुभिस्तत्र सैषा रात्रिः तेषां कृते शेषरात्रिः छाययति सकलान् यादवान् अहङ्कारदग्धान्। इति उदाहरणं समाप्तं। पुरातनानि उपमानानि मलिनानि जातानि महतामाख्यानानां प्रतीकात्म कथाः निःशेषश्रीकाः सञ्जाताः। विश्रब्धम् अचकितं विचरतां हरिणानां मध्ये मित्रभेदकरः पञ्चतन्त्रस्य शृगालः प्रविष्टः मध्ये मध्ये स्वार्थरथेन भ्रमति शृगालः चतुरकोविदः शान्तिस्थापनाय जिजीविषाया रहस्यवाचनाय द्वारं द्वारं प्रथुलजठरः मुनिमनोहारिण्यां निर्जनतायां पुरातनप्रतीकजातं सम्प्रति कालुष्येन परिप्लुतम् उद्बाहवो होतारः दिग्भ्रष्टो यज्ञाश्वः परस्परं युध्यन्ते सैनिकाः आत्मपरिचयहीनाः स्फुटिते क्षणाः मुक्तकेशास्तारकाः स्वाधिकारं याचमानाः विलुण्ठिताः भर्त्सिताः विगत सर्वस्वाः अहङ्कारप्रियैर्बाहुबलिभिः। इति बाहुबली शब्दस्य प्रयोगः। अयम् आधुनिकभाषायाः कश्चन विशिष्टः शब्दः वर्तते। एतेन विशिष्टार्थप्रयोग विचक्षणता अस्य कवेः ज्ञातुं शक्यते। प्रमोदनायको अधीतिर्कविर्वर्तते। अप एव ससर्ज आदौ इत्यादीनि श्रुतिवाक्यानि आधुनिकीं संगतिम् अवाप्नुवन्ति एतदीये काव्ये। तथैव या सृष्टिः सृष्टुराद्येत्यादि महाकविवचांस्यपि जो गुञ्जन्ति काव्यपरिधौ एतस्य विचारप्रवणता भावप्रवणता चास्य काव्यतरङ्गिण्यां समागमं कुरुतः। आधुनिकं विज्ञानमयं परामृशति। रसायनशास्त्रसूत्रमपि काव्यभाषायां रूपान्तरीकृत्य रसमयं विदधाति। क्वचित् वैदिकर्षिरिव समस्ते निसर्गे मातृतत्त्वविलसितमयं भावयति। तथा हि
उन्मुक्त वक्षोजा नदी मातृका संकोचहीना सती पाययितुमिह चेत स्थिता जलम नहीं दिव्यामृतम। पौराणिकानाम् आख्यानानां समकालिकीं व्याख्यामयम् प्रमोदनायको विधत्ते तत्रापि तर्कः प्रसरति तस्मात् आशा निःशेषतां न याता रात्रेरवसानं तु भविष्यत्येवेति तर्कः तर्केण सत्यमधिगम्यते। रात्रेरवसानं सदैव भवत्येव इति तर्कः अत्र प्रसरति समग्रेऽपि काव्यसङ्कलने। आधुनिककवितायाः भाव्यबोधोऽपि तत्र समन्वितो वर्तते। सत्यान्वेषणं सत्यानुभूतिश्चेतस्य चेतस्य काव्यस्य मर्मभूते वर्तेते। सत्यमेव जयते इति उपनिषद्वचोऽत्र सत्यापितो भवेत् इति आशास्महे इति मदीयं प्रास्ताविकं वर्तते। अनेनैव अस्य पुस्तकस्य वैशिष्ट्यं ज्ञातुं शक्यते। अपरं पुस्तकं द्वितीयं पुस्तकमपि प्रमोदनायकस्यैव वर्तते। अधरं मधुरम् इति शीर्षकान्वितं वर्तते। व्यङ्ग्यकथासङ्ग्रहः अयं वर्तते। अस्य विषये पूर्वमपि क्वचित् चर्चा मया कृता। 20-द्विसहस्रतमे वर्षे प्रकाशितमिदं सङ्कलनं वर्तते। अत्र नारायणदासस्य सम्पादकीयं वर्तते। महाकवेः वनमाली विश्वालस्य पुरोवाक् वर्तते। वनमाली विश्वालोऽपि कथाकारः वर्तते। सुविदितः रचनाकारः वर्तते। आधुनिक संस्कृत जगतः निजकथा इति शीर्षकान्विता भूमिका वर्तते प्रमोदकुमारनायकस्यैव। अत्र व्यङ्ग्यकथाः याः वर्तन्ते तासां व्यङ्ग्यकथानां शीर्षकैः क्वचित् तासां वैशिष्ट्यं ज्ञातुं शक्येत इति शीर्षकाणां वाचनं करोमि। सुखं हि मिलिते तन्त्रे पुरस्कारे सदा गतिः इति पुरस्कारप्राप्तये कथं प्रयासाः विधीयन्ते साहित्यकारैः तथा कथितैः इति चित्रणपरा कथा वर्तते। इंडिया वासिनो धन्याः इति शीर्षकान्विता कथा अत्र वर्तते। सौन्दर्यं प्रतिवेशिन्याम् इति शीर्षकान्विता इति कथा वर्तते। इति 20 कथाः एतस्मिन् अधरं मधुरम् इति शीर्षकान्विते माधुर्यानुभावके वर्तन्ते, किन्तु माधुर्यं तत्र शिष्टहास्यसमन्वितमपि व्यङ्ग्यस्य तीक्ष्णताम् अनुभावयति। तृतीयं पुस्तकं कथा शतवल्लरी इति शीर्षकान्वितं वर्तते। अत्र कथानां शती राराजते। जनार्दन हेगडे वर्यः एतस्य पुस्तकस्य प्रणेता वर्तते। प्रकाशकश्चास्य पुस्तकस्य वर्तते द्रुमिळ पब्लिकेशन्। सोऽहं क्रमाङ्कः 15 प्रश्नवाटिका मधुवनं सेंथी चित्तोडगढम् 312001 इति पिन्कोड् संख्या वर्तते। 100 रूप्यकाणि मूल्यं। 100 कथा संकलिता। सुन्दरं प्रकाशनं कृतं। बालकथानां संकलनं वर्तते। चित्राण्यपि मनोहराणि सन्ति। कथा पठनीया वर्तते। हेगडे महोदयस्य गद्यम् अतीव सौष्ठवान्वितं वर्तते। अस्माकम् आचार्यैः सौष्ठवं यथा परिभाषितं शब्दसौष्ठवं विशिष्य राराजते एतस्य गद्यबन्धे। पूर्वमपि बहवः कथासङ्ग्रहाः एतस्य जनार्दन हेगडे वर्यस्य प्रकाशिताः। अयं प्रतिष्ठितः कथाकारः वर्तते। गद्यमेव गुम्फति अयं। कविता अनेन न लिखिता इति तु शोभनं कृतम्, किन्तु गद्ये प्रवीणः वर्तते। सरलं गद्यं लिखति, सन्धिविच्छेदपुरस्सरं लिखति। क्वचित् क्वचित् सन्धिं यदि कुर्यात् तर्हि सुपाठ्यता जायेत इत्यपि अनुभूयते। किन्तु आग्रहः वर्तते यत् सर्वत्र सन्धिरेव त्रोटनीयः।
केचन तथा आग्रहं पालयन्ति, केचन सुशिष्टसन्धिबन्धपुरःसरं मनोहारि गद्यं गुम्फन्ति। विविधाः शैल्यः राराजन्ते संस्कृतसाहित्ये। अयमपि पन्थाः वर्तते, इयमपि काचन सरणिर्वर्तते। हेगडे महोदयस्य अनुबन्धः जीवनदृष्टिः उत्फुल्लम् अन्तरङ्गं संसक्तिः अनभिषङ्गः इति पञ्चकथासङ्ग्रहाः मया पूर्वं प्रकाशिताः दृष्टाः। तेषां विषये मया चर्चापि स्वकीये संस्कृतसाहित्यस्य समग्रे इतिहासे हिन्दीभाषायां चतुर्षु खण्डेषु प्रकाशिते विहिताः। क्वचित् क्वचित् एतस्यां धारावाहिन्यां प्रदत्तेषु वक्तव्येष्वपि चर्चा एतस्य कृता, अत एव अधिकं नैव वच्मि। बालकथा अपि अनेन हेगडे महोदयेन लिखिताः। बालकथा सदनम् इति 14-द्विसहस्रतमे वर्षे अस्य बालोपयोगी आदर्शप्रधान कथानां संग्रहः प्रकाशितः। उपदेशप्रवणता एतस्य कथासु बालकथासु राजते। याः प्रौढाः कथाः एतस्य वर्तन्ते, तासु कथासु समाजे याः समस्याः जागृति, तासां समस्यानां यथायथं भूतार्थकथनपूर्वकं चित्रणं विधाय अनन्तरं समस्यानाम् अत्यन्तमेव विलक्षणतया समाधानम् अनेन कथान्ते विहितम् इति काचन विशिष्टा एतस्य सरणिर्वर्तते। बालकथासु तु आदर्शप्रधानता वर्तते। कथं बालकाः बोधनीयाः इति कथा भङ्ग्या असौ उपदिशति। उपदेशोऽपि तत्र कान्तासमन्वितः उपदेशः न कर्तुं शक्यते बालानां कृते। गुरुसम्मितः उपदेशः अनेन विधीयते। सुरसम्मितोऽपि तत्र उपदेशो न भवति। एतस्य बालकथासु बालसाहित्यस्य सरणिः कथं भवेत् इति विचारः करणीयः। बालकानां केलिपरायणतया रञ्जनं विदधानः क्रीडा निमग्नान् बालकान् तेषाम् अन्तरङ्गम् अन्तर्मर्म स्पृशति कथाकारः कविताकारः बालसाहित्यस्य रचनाकारो वा इति एका सरणिः। बालकाः कथाद्वारेण बोधनीयाः इति अपरा सरणिः। ये अद्यतनाः बालकाः सन्ति ते विचक्षणाः भवन्ति। ते गूगल सर्च पुरःपरायणाः अधिकं जानन्ति। एतादृशी कथा क्वचित् क्वचित् यदि तेषां पुरः पठ्येत तर्हि एतत् सर्वम् अस्माभिः ज्ञायते इत्यपि ते कथयिष्यन्ति कदाचित्। नवीनभङ्गी यत्र आश्रिता वर्तते, पञ्चतन्त्रकथानां नूतनदृष्ट्या लेखनं कृतं, किन्तु ये आधुनिकाः बालकाः ते मया दृष्टाः। पञ्चतन्त्रकथानामपि परिवर्तनं कृत्वा समकालिकी स्थितिः तत्र समकालिकीं स्थितिं समावेश्य तत्र यदि नवीनः पाठः तेषां पुरः क्रियते, तदानीमपि ते कथयन्ति यत् ज्ञातम् एतदपि अस्माभिः ज्ञायते, यतोहि तेषां बुद्धिः तथा। ये बालकाः मया ज्ञायन्ते तेषां बुद्धिः तथा प्रकृष्टा वर्तते। ते वैदेशिकाः बालकाः क्वचित् भवन्ति, यतोहि मम परिवारजनाः विदेशेष्वपि सन्ति। ये गुरुकुलछात्राः मुग्धाः छात्राः सन्ति ते कदाचित् एताभिः कथाभिः रञ्जिताः बोधिताः वा स्युः इति आशास्महे। चतुर्थं पुस्तकम् एतस्य पुस्तकस्य प्रणेत्री वर्तते डॉक्टर रञ्जना शर्मा। संस्कृत बाललघुकथाः इति शीर्षकं वर्तते। भव्य पब्लिकेशन् भूपालनगरे वर्तते। ततः एतत् संकलनं बाललघुकथानां प्रकाशितं। प्रथमं संस्करणं विंशतिशततमे वर्षे, पञ्चविंशत्युत्तर-द्विसहस्रतमे वर्षे इति वक्तव्यं, प्रकाशितम्। मूल्यम् 80 रूप्यकाणि वर्तते। बालकथाः कथं
कीदृश्यः स्युः इति काचन दिगत्र उन्मीलिता वर्तते, किन्तु भाषायाम् अशुद्धयः बह्व्यः सन्ति, अशुद्धयः संशोधनीयाः। अन्यथा रमणीयानि चित्राणि सन्ति, नवीना सरणी अवलंबिता लेखिकया नवीनाः कल्पनाः कृता बालकानां कृते। प्राचीनाः या कथाः सन्ति ताः क्वचित् आधुनिकदृष्ट्या विपर्यासं गमिताः। एतेन क्वचित् क्वचित् चमत्कारः कथासु जायते। भाषा अवश्यमेव संशोधनीया इत्येव इत्येव उक्त्वा पुस्तकचतुष्टयपरिचयं प्रदाय विरमामि। एतत् पुस्तकचतुष्टयम् एकैकशः प्रदर्शयामि। बालसंस्कृतलघुकथा, संस्कृतबाललघुकथाः, संस्कृतकथा वल्लरी, अधरं मधुरम् इति, रात्रिर्गमिष्यति इति प्रमोदकुमारनायकस्य वर्तते इति। एतावदेव उक्त्वा अत्रैव विरमामि। सर्वेभ्यो धन्यवादाः, पुनः धन्यवादाः, नमो नमः।